सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ 22 श्रीशुक उवाच। हेमन्ते प्रथमे मासि नन्दव्रजकुमारिकाः चेरुर्हविष्यं भुञ्जानाः कात्यायन्त्यर्चनव्रतम् आप्लोत्याम्बसि कालिन्द्या जलान्ते चोदितेरुणे कृत्वा प्रतिकृतिं देवीम् आनर्चूर्नृपसैकतीं गन्धैर्माल्यैः सुरभिभिः बलिभिर्धूपदीपकैः उच्चावचैश्चोपहारैः प्रवालफलतण्डुलैः कात्यायनी महामाये महायोगिन्यदीश्वरी नन्दगोपसुतं देवी पतिं मे कुरुते नमः इति मन्त्रं जपन्त्यस्ताः पूजां चक्रुः कुमारिकाः। एवं मासं व्रतं चेरुः कुमार्यः कृष्णचेतसः भद्रकालीं समानर्चुः भूयानन्दसुतः पतिः उषस्युत्थाय गोत्रैः स्वैरन्योन्याबद्धबाहवः कृष्णम् उच्चैर्जगुर्यान्त्यः कालिन्द्यां स्नातुमन्वहं नद्यां कदाचिदागत्य तीरे निक्षिप्य पूर्ववत् वासांसि कृष्णं गायन्त्यो विजहृर्सलिले मुदा भगवांस्तदभिप्रीत्य कृष्णो योगेश्वरेश्वरः वयस्यैरावृतस्तत्र गतस्तत्कर्मसिद्धये तासां वासांस्युपाधाय नीपमारुह्य सत्वरः हसद्भिः प्रहसन् बालैः परिहासमुवाचः अत्रागत्या बलाः कामं स्वं स्वं वासः प्रगृह्यतां सत्यं ब्रवाणिनो नर्म यद्यूयं व्रतकर्षिताः न मयोधितपूर्वं वा अनृतं तदिमे विदुः एकैकशः प्रतीच्छध्वं सहैवोत्त सुमध्यमाः तस्य तत्क्ष्वेलितं दृष्ट्वा गोप्यः प्रेम परिप्लुताः व्रीडिताः प्रेक्ष्य चान्योन्यं जातः साननिर्ययुः एवं ब्रुवति गोविन्दे नर्मना क्षिप्तचेतसः आकण्ठमग्नाशीतोधि वेपमानास्तमब्रुवन् मानयम्बोः कृता स्वां तु नन्दगोपसुतं प्रियं जानीमोऽङ्गव्रजश्लाघ्यं देहि वासांसि वेपिताः श्यामसुन्दरते दास्यः करवाम तवोदितं देहि वासांसि धर्मज्ञ नो चेद् राज्ञे ब्रुवामहे। श्री भगवानुवाच भवद्भ्यो यदि मे दास्यो मयोक्तं वा करिष्यत अत्रागत्य स्ववासांसि प्रतीच्छन्तु शुचिस्मिताः ततो जलाशयात् सर्वा दारिका शीतवेपिताः पानिभ्यां योनिमाच्छाद्य प्रोत्तेरुशीतकर्षिताः भगवानागता वीक्ष्य शुद्धभावप्रसादितः स्कन्धे निधाय वासांसि प्रीतः प्रोवाच सस्मितं यूयं विवस्त्राय दपोधृतौ रता व्यगाहतैतद्धतु देवहेलनं बद्ध्वाञ्जलिं मूर्धन्यापनोत्ये हंसः कृत्वा नमोदो वसनं प्रगृह्यताम् इत्यच्युतेनाभिहिता व्रजा बलाः मत्वा विवस्त्रा प्लवनं व्रतच्युतिं
तत्पूर्तिकामास्तदाशेषकर्मणां साक्षात्कृतं नेमुरवध्यमृग्यतः तास्तथावनता दृष्ट्वा भगवान् देवकीसुतः वासांसि ताभ्यः प्रायच्छत् करुणस्तेन तोषितः दृढं प्रलब्धास्त्रपया च पिताः प्रस्तोभिताः क्रीडनवच्चकारिताः वस्त्राणि चैवापहृतान्यताप्यमुं तानाभ्यसूयन् प्रियसङ्गनिर्वृताः परिधाय स्ववासांसि प्रेष्ठसङ्गमसज्जिताः गृहीतचित्ता नो चेलुः तस्मिन् लज्जायिते क्षणाः तासां विज्ञाय भगवान् स्वपादस्पर्शकाम्यया धृतौ व्रतानां सङ्कल्पम् आह दामोदरो अबलाः सङ्कल्पो विदितः साध्व्यो भवति नामदर्शनं मयानुमोदितः सोऽसौ सत्यो भवितुमर्हति न मय्यावेशितधियां कामः कामाय कल्पते वर्जिता क्वथिता दानाः प्रायो बीजाय नेष्यते याता भलाव्रजं सिद्धा मयेमारंस्यत क्षपाः यद्उद्दिश्य व्रतमिदं चेरुरार्यार्चनं सतीः श्रीशुक उवाच इत्यादिष्टा भगवता लब्धकामाः कुमारिकाः ध्यायन्त्यस्तत्पदाम्बोजं कृच्छ्रान्निर्विविशोर्व्रजम् अत गोपैः परिवृतो भगवान् देवकीसुतः बृन्दावनात् गतो दूरं चारयन् घासहाग्रजः निदाघार्कातपे दिग्ने छायाभिस्वाभिरात्मनः आतपत्रायितान् वीक्ष्य द्रुमाणाः व्रजौकसः हे स्तोककृष्ण हे अंशो श्रीधामान् सुबलार्जुन विशालर्षभतेजस्विन् देवप्रस्थवरूतप पश्यतैतान् महाभागान् परार्तैकान्तजीवितान् वातवर्षातपहिमान् सगन्तो वारयन्ति नः अहो येषां वरं जन्म सर्वप्राण्युपजीवनं सुजनस्येव येषां वै विमुखा यान्ति नार्तिनः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्ति तूक्मैः कामान् वितन्वते ये तावत् जन्म साफल्यं देहिनां इह देहिषु प्राणैरर्थैर्धिया वाचा श्रेययेवाचरेत् सदा इति प्रवालस्तबक फलपुष्पदलोत्करैः तरूणां नम्रशाकानां मध्ये यमुनां गतः तत्र गाः पाययित्वापः सुमृष्टा शीतला शिवाः ततो नृपस्वयं गोपाः कामं स्वादुपपुर्जलं तस्यावुपवने कामं चारयन्तः पशून् नृप कृष्णरामावुपागम्य क्षुधार्ता इदमब्रुवन्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीवस्त्रापहारो नाम 22 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।
ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ त्रयोविंशोऽध्यायः। गोपावोचुः राम राम महावीर्य कृष्णदुष्टनिबर्हन येषा वै बाधते क्षुण्णः तच्चान्तिं कर्तुमर्हतः। श्रीशुक उवाच इति विज्ञापितो गोपैः भगवान् देवकीसुतः भक्ताया विप्रभार्यायाः प्रसीदन्निदमब्रवीत्। प्रयातदेव यजनं ब्राह्मणा ब्रह्मवादिनः सत्रमाङ्गिरसं नाम यासते स्वर्गकाम्यया तत्र गत्वौधनं गोपाः याचतास्मद्विसर्जिताः कीर्तयन्तो भगवतः आर्यस्य मम चाभिधाम् इत्यादिष्टा भगवता गत्वा याचन्त ते तथा कृताञ्जलिपुटा विप्रान् दण्डवत्पतिता भुवि। हे भूमिदेवा शृणुत कृष्णस्याधीशकारिणः प्राप्ताञ्जानीत भद्रं वो गोपान्नो रामचोदितान् गाश्चारयन्तावविदूरवोधनं रामाच्युतौ वो लशतो बुभुक्षितौ तयोर्द्विजवोधनमर्तिनोर्यधि श्रद्धा च वो यच्छत धर्मवित्तमाः दीक्षाया पशुसंस्थायाः सौद्रान्मन्याश्च सत्तमाः अन्यत्र दीक्षितस्यापि नान्नमश्नन् हि दुष्यति इति ते भगवत्याज्ञां शृण्वन्तोऽपि न शुश्रुवुः। क्षुद्राशा भूरि कर्माणो बालिशा वृद्धमानिनः देशः कालपृथग्द्रव्यं मन्त्रतन्त्रार्थविजोग्नयः देवता यजमानश्च क्रतुर्धर्मश्च यन्मयः तं ब्रह्म परमं साक्षात् भगवन्तमादोक्षजं मनुष्यदृष्ट्या दुष्प्रज्ञाः मर्त्यात्मानो न मेनिरे न ते यथोमिति प्रोचुः न नेति च परन्तप गोपा निराशाः प्रत्येत्य ततोचुः कृष्णरामयोः तद्वोपाकर्ण्य भगवान् प्रहस्य जगदीश्वरः व्याजहार पुनर्गोपान् दर्शयन् लौकिकीं गतिं मां ज्ञापयत पत्नीभ्यः ससङ्कर्षणमागतं दास्यन्ति काममन्नं वः स्निग्धा मय्युषिता धिया गत्वा तपत्नीशालायां दृष्ट्वा आसीना स्वलङ्कृताः नत्वा द्विजसतीर्गोपाः प्रश्रिता इदमब्रुवन् नमो वो विप्रपत्नीभ्यो निबोधत वचांसि नः इतो अविधूरे चरता कृष्णेनेहेषिता वयम् गाश्चारयन् स गोपालैः स रामो दूरमागतः बुभुक्षितस्य तस्यान्नं सानुगस्य प्रधीयतां श्रुत्वाच्युतम् उपायातं नित्यं तद्दर्शनोत्सुकाः तत्कथाक्षिप्तमनसो बभूवुर्जातसम्भ्रमाः चतुर्विधं बहुगुणम् अन्नमादाय भाजनैः अभिसस्रुः प्रियं सर्वाः समुद्रम् इव निम्नगाः निषिध्यमानाः पतिभिः भ्रातृभिर्बन्धुभिः सुतैः भगवत्युत्तमश्लोके दीर्घश्रुतधृताशयाः यमुनोपवने शोक नवपल्लवमण्डिते विचरन्तं वृतं गोपैः साग्रजं ददृशु स्त्रियः श्यामं हिरण्यपरिधिं वनमाल्यबर्गधातुप्रवालनट वेषमनुव्रतांसे विन्यस्तहस्तं इतरेण धुनानमब्जं कर्णोत्पलालककपोलमुखाब्जहासं प्रायश्रुतप्रियतमोदयकर्णपूरैः अस्मिन् निमग्नमनसस्तमताक्षिरन्ध्रैः
अन्तः प्रवेश्य सुचिरं परिरभ्यतापं प्राज्ञं यथाभिमतयो विजहुर्नरेन्द्र तास्तथा त्यक्तसर्वाशाः प्राप्ता आत्मदिदृक्षया विज्ञाया किल दृग्दृश्राः प्राह प्रहसिताननः स्वागतं वो महाभागाः आस्यतां करवाम किं यन्नो दिदृक्षया प्राप्ताः उपपन्नम् इदं हि वः नन्वद्धामयि कुर्वन्ति कुशला स्वार्थदर्शनाः अहेतुक्यव्यवहितां भक्तिमात्मप्रिये यथा प्राणबुद्धिमनस्वात्म दारापत्यधनादयः यत्सम्पर्कात् प्रियासन् ततः कोऽन्वपरः प्रियः तद्याता देवयजनं पतयो वो द्विजातयः स्वसत्रं पारयिष्यन्ति युष्माभिर्गृहमेदिनः पत्न्यौचुः मैवं विभोर्हति भवान् गतितुं नृशंसं सत्यं कुरुष्व निगमं तव पादमूलं प्राप्ता वयं तुलसीधाम पदावसृष्टं केशैर्निवोढमतिलङ्घ्य समस्तबन्धून् गृह्णन्ति नो न पतयः पितरौ सुता वा न भ्रातृबन्धुः सुहृदः कुत एव चान्ये तस्माद्भवत्प्रपदयोः पतितात्मनां नो नान्या भवेद्गतिररिन्दम तद्विदेहि। श्रीभगवानुवाच पतयो नाभ्यसूयेरन् पितृभ्रातृसुतादयः लोकाश्च वो मयोपेताः देवाप्यनुमन्वते न प्रीतये अनुरागाय यङ्गसङ्गो नृणां इह तन्मनोमयि युञ्जानाः अचिरान् मामवाप्स्यत। श्रीशुक उवाच इत्युक्ता द्विजपत्न्यस्ताः यज्ञवाटं पुनर्गताः ते चानसूयवस्वाभिः स्त्रीभिः सत्रमपारयन् तत्रैका विद्रुता भर्त्रा भगवन्तं यथाश्रुतं हृदोपगुह्य विजगौ देहं कर्मानुबन्धनं भगवानपि गोविन्दः तेनैवान्येन गोपकान् चतुर्विधेनाशयित्वा स्वयं च बुभुजे प्रभुः एवं लीला नरवपुर्नृलोकमनुशीलयन् रेमे गोगोपगोपीनां रमयन् रूपवाकृतैः अतानुस्मृत्य विप्रास्ते अन्वतप्यन् कृतागसः यद्विश्वेश्वरयोर्याज्ञाम् अहन्मन्नृवडम्भयोः दृष्ट्वा स्त्रीणां भगवति कृष्णे भक्तिमलौकिकीम् आत्मानं च तया हीनम् अनुतप्ता व्यगर्हयन् दिग्जन्मनस्त्रिवृद्विद्यां दिग्व्रतं दिग्बहुज्ञतां दिक्कुलं दिक्क्रियादाक्ष्यं विमुखाये त्वदोक्षजे नूनं भगवतो माया योगिनामपि मोहिनी यद्वयं गुरवो नॄणां स्वार्थे मोह्यामहे द्विजाः अहो पश्यत नारीणाम् अपि कृष्णे जगद्गुरो दुरन्तभावं यो विद्यते मृत्युपाशान् गृहाभिधान् नासां द्विजाति संस्कारो न निवासो गुरावपि न तपो नात्ममीमांसा न शौचं न क्रियाशुभाः अतापि उत्तमश्लोके कृष्णे योगेश्वरेश्वरे भक्तिर्दृढा न चास्माकं संस्काराधिमतामपि ननु स्वार्थविमूढानां प्रमत्तानां गृहे हया अहो न स्मारयामास गोपवाक्यैः सतां गतिः अन्यथा पूर्णकामास्य कैवल्याज्ञाशिषां पतेः ईशितव्यै किमस्माभिः ईशस्यैतद्विडम्बनं हित्वान्यान् भजते यं श्रीः
पादस्पर्शाशया सकृत् आत्मदोषापवर्गेण तज्ञाज्ञा जनमोहिनी देशः कालः पृथक् द्रव्यं मन्त्रतन्त्रद्विजोग्नयः देवता यजमानश्च क्रतुर्धर्मश्च यन्मयः स एष भगवान् साक्षात् विष्णोर्योगेश्वरेश्वरः जातो यदुष्वित्य शृण्म हि अपि मूढा न विद्महे अहो वयं धन्यतमाः येषां नस्तादृशी स्त्रियः भक्त्या यासां मतिर्जाता अस्माकं निश्चलाहरो नमस्तुभ्यं भगवते कृष्णाया कुण्डं एतसे यन्मायामोहितधियो भ्रमामः कर्मवर्त्मसु स वै नाद्यः पुरुषः स्वमायामोहितात्मनाम् अविज्ञातानुभावानां क्षन्तुमर्हत्यतिक्रमम् इति स्वागमनुस्मृत्य कृष्णे ते कृतहेलनाः दिदृक्षवोऽप्यच्युतयोः कंसाद्भीता न चाचलन्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे यज्ञपत्न्युद्धरणं नाम त्रयोविंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।